श्री तुलसीदास कृत श्रीरामस्तुति पठिस्तुन्नवार बालसुब्रह्मण्यं कलवलपल्लि श्रीरामचन्द्र कृपालु भजु मनहरण भव भय दारुणम् नव कञ्जलोचन कञ्जमुख करकञ्जपद कञ्जावरुणं कन्दर्पागणितामि कर, तच्छवि नवनीलनीरजसुन्दरं वटपीतमानहु जनकसुतावरं। जनकसुतावरं जनकसुतावरम् दिनेसे दानव दैत्यवंशनिकन्दनं रघुनन्दनन्दकन्द मुकुट कुण्डल तिलक शिरमुकुटकुण्डलतिलकचारु उदार अङ्गविभूषणम् संग्रामजित शरचापधर संग्रामजित सङ्ग्रामजितखरदूषणम् इति वदति तुलसीदासशङ्करशेषमुनिमनोरञ्जनम् मम हृदय कंजनिवास कुरु का खल दल कामादि खल दल